पञ्चमोऽध्यायः। हरिः ओं नमस्ते रुद्रमन्यः उदोदरिघवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वाशन् समया गिरिशन्ताभिजातश्रीः तयानस्तन्वाशन् समया गिरिशन्ताभिजातश्रीः या विभुङ्गिरिसन्तहस्ते विभजतमे शिवाङ्गिरित्रतां कुर्माहि पुंसीः पूर्वञ्जगतो नमः सर्पिञ्जराय त्रिधीमते पतीनां पतये नमः जटाशमसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रहामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा भेगजी शिवा रुद्रस्य भेगजी तयानो मृगजीवसि परिणो रुद्रस्य हेतुर्विरक्तिपरित्वेकस्य दुर्मतिरकार्योः सदेमहि एकदे रुद्रभागः सहस्र